मम वयम् अस्माकम् अनातिविद्या वासना वासितान्तकरणावृत्त्याः विचित्राभिः कर्मगतिभिः विचित्रासु योनिषु अनेकदा जनित्वा केनापि पुण्यकर्मविशेषेण ईश्वरानुग्रहेण च दुर्लभाति दुर्लभं मानवं देहम् आसादितवताम् आजन्मनः कृतानां ज्ञाताज्ञातानां लघुस्थूलसूक्ष्माणां समस्तमहापातकोपपातकानां निःशेषपरिहारपूर्वकं चतुरशीतिवय व्यतीते सति शास्त्रोक्तविध्यनुसारेण कृतस्य सहस्रचन्द्रोद्यापनकर्म सहस्रचन्द्रोद्यापनकर्मणि श्रीचन्द्रहरेः प्रसादात् पुत्र पौत्रादीनाम् आयु आरोग्य ऐश्वर्याद्यभिवृद्ध्यर्थं स्वस्य च कृत्य भोज्य गम्य पेय वाच्या वाच्य कर्मानुसन्धानवशात् उत्पन्नानां ज्ञाताज्ञात शुष्कार्द्र लघुगुर्वादिपानां क्षयपूर्वकं चन्द्रमार्गेण हरिपदप्राप्त्यर्थं श्री प्राप्त्यर्थं वा अन्ते श्री साक्षात् ब्रह्मतत्त्वसाक्षात्कारार्थं श्रीदीपकलश गणेशपूजनपूर्वकं चन्द्रसहस्रपूजनं तदङ्गत्वेन तत्रादौ दीपकलश गणेशपूजनपूर्वकं चन्द्रहर्यादि अत्र स्थापितानां देवानां देवीनां च यथालब्धोपचारैः पूजनम् अहं करिष्ये वा प्रतिनिधिद्वारा अहं कारयिष्ये तत्सन्न मम। अग्नि पूजा ठिक छ है छ ल भने ओम पृष्ठो ल उच्चारण गरौँ। ओम पृष्ठो देवी पृष्ठो अग्नि पृथिव्यां पृष्ठो विश्वा ओषधीरा विवेश वैश्वानरः सहसा पृष्ठो अग्नि सनो दिवा सरिकस्तातु नक्तम्। ओम कर्मसाक्षी दीपनारायणाय नमः। आवाहनं समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। मुखे आचमनीयं समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। पंचामृत स्नानान्ते पुनः स्नानं समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। शुद्धोदक स्नानान्ते वस्त्रोपवस्त्रे समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। वस्त्रोवस्त्रान्ते तान्ते आचमनीयं जलं समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। चन्दनं समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। अक्षादमानः विश्वापयुनानि विद्यायणाय नमः। कृताय पूजाय साधुनाथे द्रव्यदक्षिणां च समर्पयामि कर्मसाक्षी दीपनारायणाय नमः। अनया पूजया कर्मसाक्षी दीपनारायण प्रियताम् अर्पण गर्दिउँ। अब धूपबत्ती नैवेद्य भरे समग्रमा गरौँ है। ॐ दीपनारायणाय नमः। ततः कलशपूजनम्। ॐ कलशस्थवर्णाय नमः। वर्णं पूजयामि कलशस्थवर्णाय नमः। आसनं समर्पयामि ॐ कलशस्थवर्णाय नमः। पादौ पाद्यं जलं समर्पयामि ॐ कलशस्थवर्णाय नमः। ॐ हस्तयो अर्घ्यं जलं समर्पयामि कलशस्थवर्णाय नमः। मुखे आचमनीयं जलं समर्पयामि कलशस्थवर्णाय नमः।